ओम धाता पुरस्ताद्यमुदा जहारा शक्रः प्रविद्वान् प्रतिशस्ततस्रः तमेवं विद्वानमृतः भवति नान्यः पन्था अजनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वन्नारायणं हरिः विश्वमेवेनं पुरुषस्तद्विश्वमुपजीवति त्वं विश्वस्याप्नेस्तशास्त्रं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मदत्तं नारायणः परः नारायणपरो ध्याताध्यां नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिस्तरत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविमूषभद्रेणुतं विश्वशम्भुवम् आत्मकोशप्रतीकाशकं हृदयं चाप्यथो दुःखम् अथो दिष्ट्यापि दस्यान्ते नाभ्यापि परितिष्ठति कालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकुशिलाभिस्विलम्बत्याकोशसन्निभं तस्याङ्केषु चिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानक्तिर्भिष्टार्तिर्भिष्टतो मुखः सोऽभ्यभुक्तिभजनतिष्ठन् आहारमजरः कविः वीर्यगोत्थमधस्यारी हस्पजस्तस्य सन्तता संतापयति स्तं देहमापादतलमस्तकः तस्य मध्ये बह्निशिखा अणीयोऽवस्थितः नीलतो यदमध्यस्थाद्विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीताभास्वस्यनूपमा तस्यास्ति खाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मशशिभः विश्वेन्द्रस्योऽक्षरः परमस्वराड् कर्तकं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः पद्मे स्थितां पद्मवर्णां तामिहोपह्मये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टानुधारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिम्बः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिबुद्धिं ददातु मे शुक्तिपाशामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्यर्नुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां
पुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां स्वामिहोपह्वयेश्वरीं मानसः काममापूर्तिं वाचः सत्यमसीमहि वसूनां रूपमन्नस्य वयसिश्रेयतां यशः कर्तमेन प्रजा भूता मयि सम्भव कर्तना श्रियं वासय मे कुले मातरं पद्ममालिनी आपःसृजन्तु स्निग्धानि चित्रीतमसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं मङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममामः आर्द्रां यःकरिणीं यष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतिं कामो दास्योऽस्मान् विद्येयं पुरुषानहम् यस्सुचिप्रयतो भूत्वा युहुयाताद्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् आनन्दः कर्तमश्चैव चित्रीहरितविश्रुताः हर्षयस्ते त्रयः पुत्रा स्वयं श्रीदेवी देवता पद्मासने पद्मभूरो पद्माक्षे पद्मसम्भवे मां भजस्व पद्माक्षे येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तस्वाजा विकोरधम् प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता प्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां मोकैकदीवां
लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां